हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिकौ सर्वस्य पृथ्व्या तिष्ठदशाङ्गुलम् पुरुष एवेदकौ सर्वं यद्भूतं जश्च भाव्यम् भूतामृतत्वशेषानो जतन्नेनातिरोहति एतावानस्य महिमा तो जायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽस्येह भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो मया कृष्णेन निहताः सार्जुनेन रणेषु ये प्रवर्तयिष्यन्त्यसुरा स्ते त्वधर्मं यदाक्षितो धर्मदेवा तदा भक्तात् अहं नारायणो मुनिः जनिषे कौशले देशे भूमो हि समगो द्विजः मुनिशापानृतां प्राप्ता नृषिंस्तात तथोद्धवम् ततो वीतासुरेभ्योऽहं सद्धर्मां स्थापयन् सद्धर्मां स्थापयन् बोलो स्वामीनारायण भगवाननी जय। श्री हरि कृष्ण महाराजनी जय। श्री राधारमण देवनी जय। श्री लक्ष्मी नारायण देवनी जय। श्री नर नारायण देवनी जय। श्री गोपीनाथ जी महाराजनी जय। श्री मदन मोहन जी महाराजनी जय। श्री काष्ठभंजन देवनी जय। अथ सप्तत्रिंशोऽध्यायः। राजोवाचः स्वामिनारायणाय स्वाहा। ध्यायन्ति भगवन्तं सा भक्तिः सम्प्रापकां गतिं ततो हरिश्च किं चक्रे ब्रूह्युन्तन्मे महामुने स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा। तस्यां ध्यानस्थितायां तु भूपासीदरुणोदयः विधातुमाह्निकं कृष्णः स्नात्वाज्ञागारमाविशत् स्वामिनारायणाय स्वाहा। ददर्शस्था अध्यायन्ति हरिं तं हृदयाम्बुजे आविर्भूतं यथा दृष्टं प्रथमाश्रम संस्थितं स्वामिनारायणाय स्वाहा। प्रसन्नमुखचन्द्राभं वारिजच्छदलोचनं द्विभुजं रमणीयाङ्गं श्यामसुन्दरविग्रहं स्वामिनारायणाय स्वाहा। कोपीनाच्छादनं श्वेत उतरीयं च बिभ्रतं नक्तक्वाबबुद्धिकुटील श्याम सूक्ष्म शिरोरुहं स्वामिनारायणाय स्वाहा। सितयज्ञोपवीतं च करात्तजपमालिकां कंठस्थ सूक्ष्म तुलसी काष्ठस्रग्द्वयशोभनं स्वामिनारायणाय स्वाहा। भाले कंठे च हृदये भुजयोः शोभनानि च काश्मीरचन्द्रकोपेतान् ऊर्ध्वपुण्ड्राणि बिभ्रतं स्वामिनारायणाय स्वाहा। एवं हरिं सा पश्यन्ति पृथक् स्वात्मानमैक्षत देहेन्द्रियमनःप्राणगुणेभ्यस्तत्प्रकाशकं स्वामिनारायणाय स्वाहा। सन्मात्रं तं ब्रह्मणैक्यमापन्नं यक्षरेण च सा ददर्श तस्मिन् स तमेव समवेक्षत स्वामिनारायणाय स्वाहा। सोऽथ स्वमेव श्रीकृष्णं जानन्तीं निश्चयेन तां तद्रूपं दर्शयामास साश्चर्यं सा तमैक्षत स्वामिनारायणाय स्वाहा। कोटिकन्दर्पलावण्यं नवीन जलदासितं प्रत्यङ्गनि निहस्तरत्कोटिकोटिचन्द्रसमुद्युतं स्वामिनारायणाय स्वाहा। शुद्धहेमाभवसनं रत्नकाञ्ची मनोहरं मयूरबर्हमुकुटं मकराकृतिकं
नाभिकुण्डलं स्वामिनारायणाय स्वाहा कण्ठोलसत्कौस्तुभं च मुक्ताहारविभूषणं वैजयन्तीं स्रजं कण्ठे ददतं च मनोहरां स्वामिनारायणाय स्वाहा भुजयोः कटके हैमे शृङ्खले चाङ्गदे शुभे दधतं नूपुरे चाङ्घ्र्योः किशोरं चारुलोचनं स्वामिनारायणाय स्वाहा नटवर्यसमाकल्पं चन्दनेन सुचर्चितं पुष्पान् हारान् शेखरांश्च बिभ्रतं चावतंसकौ स्वामिनारायणाय स्वाहा द्विभुजं वादयन्तं च मुरलीं मधुरस्वरम् आश्चर्यदर्शनं तं च दृष्ट्वा हृष्टाननामसा स्वामिनारायणाय स्वाहा पुनस्तमथ सा पश्यद् यथा पूर्वमवस्थितं वर्णिवेशं स्तनयनं ततो नत्वानुनावतं स्वामिनारायणाय स्वाहा भक्तिर्वाच स्वामिनारायणाय स्वाहा यः पातुं सदमर्त्यविप्रवृषगास्तिष्यावृषाढ्यासुर व्रातेभ्यो जनिमद्बृहत्करुणया येकान्तधर्मप्रियः मूलाज्ञानतमश्च यार्कविधृता नेकावतार प्रभो वर्ण्याकल्पवते नमोऽस्तु हरये तस्मै परेशायते स्वामिनारायणाय स्वाहा सर्वं सहावनधनञ्जय गन्धवाः नन्तार्यमाम्बुजहरामृतवाहमित्रे सत्प्रेमवत्युदितसाधुगुणात्मनिष्ठे बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा एकान्तधर्मधरधीरवराभयाङ्क पाणेघसङ्घदवदावसमाभिधान अग्न्याधरामरधरामरसाधुरक्षे बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा पाषण्डषण्डपरिखण्डनपण्डित श्री गोलोकधामगमितामितभक्तजीवे भक्तेप्सिताखिलपुमार्थवितानकल्पे बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा हिंसाविहीनमखवर्तनदैवपित्र्य कृद्धर्मवेदनविरागभक्तिबोधे शुद्धे बृहद्व्रतमहाव्रतशान्तदान्ते बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा सत्शास्त्रसंश्रयजितेन्द्रियसत्यसत्य सङ्कल्पमाधव हरि द्विजसाधु पूजे श्राद्धे समाधिमतियोगकला प्रवृत्तो बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा दम्भात्तवैदिकपथासुरदेशिकक्ष्मा पालोच्छिदे ऋणमुखाशयनो दहेतो विश्वासुभृत्करुणता पितृभावभाजी बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा ऐश्वर्यसारविनय प्रतिभानवद्य विद्यातपोनय सदा ग्रहदानिताढ्ये नानासुलक्षणविलक्षितसौम्यमूर्ते बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा पूर्णेन्दुनिन्दिवदनाम्बुजपत्रनेत्रे वासो विभूषणसुवेशसुदर्शनीये
मन्दस्मिते क्षणहृताखिलजीवदैन्ये बुद्धिः सदा त्वयि हरे मम निश्चलास्तु स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा इति संस्तुतिवती कृष्णं तत्समाहितमानसा विलीनमूलमाया सा विरारमाचलस्थितिः स्वामिनारायणाय स्वाहा। पपातदेहस्तर्ह्येव नैवा बुध्यत तं तु सा सद्यो दिव्यतनुं प्राप जनादृश्यां यथा पुरा स्वामिनारायणाय स्वाहा। तय्येव स्वपतिं प्रेम्णा सेवमाना निरन्तरं श्रद्धादिभिः सह वात्सीद् द्विमुक्ता ब्रह्मशापतः स्वामिनारायणाय स्वाहा। विक्रमार्कशकस्याब्दे वसुवेदगजेन्दुभिः प्रमिते वर्तमाने च भास्करे नीचराशिगे स्वामिनारायणाय स्वाहा। ऊर्जे मासि सिते पक्षे दशम्या मन्दवासरे विहायं भौतिकं देहं भक्तिः सिद्धदशां ययो स्वामिनारायणाय स्वाहा। परिवेष्ट्य स्थितास्तां च तदा तद्बन्धवोऽखिलाः विसंज्ञां नष्टनाडीं च दृष्ट्वा जानन् मृतेति ते स्वामिनारायणाय स्वाहा। रुदन्ति स्म भृशं तर्हि तत्पुत्राज्ञातिबान्धवाः आश्वासयत्तान् धर्मस्तु लौकिकीं दर्शयन् गतिं स्वामिनारायणाय स्वाहा। यथा शास्त्रं यथा वित्तम् ऊर्ध्वदैहिककर्मसः कारयामास धर्मज्ञस्तस्या ज्येष्ठेन सूनुना स्वामिनारायणाय स्वाहा। कृष्णस्तु तस्यां नृपदीव्यदेह मुपागतायां निजमातृभावं चक्रे सुधीस्वाग्रजयोषितायां तं मानयेन्नेव सदानुवृत्त्या स्वामिनारायणाय स्वाहा। इति श्री सत्सङ्गीजीवने नारायणचरित्रधर्मशास्त्रे प्रथमप्रकरणे प्रेमवत्या दिव्यगतिप्राप्तिनाम 37 स्वामिनारायणाय स्वाहा। बोलो स्वामिनारायण भगवाननी जय। अथ 38 सुव्रत उवाच स्वामिनारायणाय स्वाहा। अथ धर्मः स्वधर्मस्थः सांख्ययोगमुपाश्रितः सेव्यमानः सुतेर्भेजे कृष्णमेव दिवानिशं स्वामिनारायणाय स्वाहा। त्यक्तप्रवृत्तिकर्मासौ विरक्तो विषयेष्वलं चितस्वादो मिताहारो ब्रह्मचर्यव्रते रतः स्वामिनारायणाय स्वाहा। तपः कृषिं कृत तनुर्ध्यानयोगबलोर्जितः पुत्ररूपे भगवती गाढस्निग्धमना अभूत् स्वामिनारायणाय स्वाहा। तपोयोगविशुद्धात्मा लक्षणैराङ्गिकैरथ स्वाप्नेश्चासन्न मृत्युत्वं सोवेच्छास्त्रदृशात्मनः स्वामिनारायणाय स्वाहा। ततः श्रीमद्भागवत दशमस्कन्धमादरात् नियमेन पठन् नित्यं चिन्तयन् कृष्णमात्मनि स्वामिनारायणाय स्वाहा। प्रतिमासं मासिकानि प्रेमवत्या अकारयत् तथोनमासिकं श्राद्धं त्रैपक्षं च यथाविधि स्वामिनारायणाय स्वाहा। उन्नषाण्मासिकं श्राद्धं ततः षाण्मासिकं नृपः सहस्रशतस्रविप्रान् यथेप्सित भोजयत स्वामिनारायणाय स्वाहा। सप्तमे मासिके चासौ भोजयित्वा द्विजोत्तमान् विसृज्य बुभुजे साकं निजबन्धुजनादिभिः स्वामिनारायणाय स्वाहा। ज्वरार्तिरासीन् महति शरीरे तस्य तद्दिने तदान्तकालने कट्यं विविधे सोऽपि चेतसा स्वामिनारायणाय स्वाहा। विहाय सर्वतः सङ्गं कृष्णध्यानपरायणः एकादश्यां निर्जलायां कृष्णं विप्रेरपूपुजत् स्वामिनारायणाय स्वाहा। निशि सुप्तेषु सर्वेषु पादसंवाहनं पितुः कुर्वन् हरिर्जागार सह जागरणव्रती स्वामिनारायणाय स्वाहा। निद्रामलभमानोऽथ ज्वरवेदनया वृषः समाधिं सहसा प्राप हरेरेवेच्छया नघ स्वामिनारायणाय स्वाहा।
ब्रह्मज्योतिश्चये तत्र विहरन्तं बृहद्वने यथा पुरेक्षितं कृष्णं ददर्श मुरलीकरं स्वामिनारायणाय स्वाहा। तद्दर्शनानन्दसमुद्रमग्नः संहृष्टरोमाश्रुकलावृताक्षः ससम्भ्रमं दण्डवदानमत्तं तस्थो ततः प्राञ्जलिरग्रतोऽस्य स्वामिनारायणाय स्वाहा। तं वीक्ष्यमाणः सहसा हरिमेवेक्षतात्मजः कृष्णतुल्याखिलाकारं वर्णिवेशमवस्थितं स्वामिनारायणाय स्वाहा। अवतीर्णो नु च गृहे श्रीकृष्णो हरिसंज्ञया अस्तीति तत्क्षणे तस्य स्मृतिरासीन्नराधिप स्वामिनारायणाय स्वाहा। यावदाश्लिष्यति प्रेम्णा तं तावत् सतिरोददे व्युत्थितोऽसौ ददक्षाग्रे निजसेवा परं हरिं स्वामिनारायणाय स्वाहा। तं गाढं सपरिष्वज्य पुलकाङ्गोऽश्रुलोचनः प्रणम्य प्रार्थयामास नृनाट्य पिहितेश्वरं स्वामिनारायणाय स्वाहा। धर्म उवाच स्वामिनारायणाय स्वाहा। ज्ञातो सद्य हरे मयाखिल जगत् स्वामी त्वमेक प्रभुर्मत्प्रेष्ठो वरदो जगद्गुरुरजः श्रीकृष्ण एव स्वयं भक्ता भीष्टफलप्रदस्तु नुभृतां सेव्य सदा श्रेयसे मायायाः परतः पराय विभवे तस्मै नमस्तेस्तु मे स्वामिनारायणाय स्वाहा। स एव कृष्णो भगवान् स्वमीशः साक्षात् परं ब्रह्म हि निर्गुणं यत् ऋतं विधातुं निजवाक्यमत्र मत्पुत्रनाट्यं धरसि स्वतन्त्रः स्वामिनारायणाय स्वाहा। हरे शरीरं खलु पञ्चमेर्षे पतिष्यतीति प्रतिभाति घस्त्रिः न तद्वयं किश्चिदपि स्वचित्ते ममास्ति यत्त्वं दृढमाश्रितोऽसि स्वामिनारायणाय स्वाहा। एकस्तु खेदो हृदि जायते मे कथं सहिष्ये विरहं तवेति देहान्तराप्तावपि ते वियोगो मा भून्ममेति त्वदहं वृणोमि स्वामिनारायणाय स्वाहा। श्रीभगवानुवाच स्वामिनारायणाय स्वाहा। दिष्टया तात्वया ज्ञातं मत्स्वरूपं यथा स्थितं ज्ञेयं प्राप्यं च ते किंचित् नावशिष्टं मतः परं स्वामिनारायणाय स्वाहा। हित्वेमं भौतिकं देहं दिव्यदेहेन सर्वदा मत्पार्श्व एव स्वजनैः साकं स्थास्यस्य संशयं स्वामिनारायणाय स्वाहा। अतश्चिन्तां विहायेव निसङ्गो मत्परायणः विशुद्धेनात्मनि हृदा मद्ध्याननिरतो भव स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा। एवमुक्तो भगवता सोतिरुष्टमना वृषः नमस्यंस्तं जगादेत्थं विनष्टाखिलवासनः स्वामिनारायणाय स्वाहा। प्रतिकर्तुमत्र नहि कोऽपि भवदुपकृतिं विनाञ्जलिं प्रभवति तत ऊरुमोह हरे चरणाम्बुजं तव नतोऽस्मि दण्डवत् स्वामिनारायणाय स्वाहा। इत्युक्त्वा तमसो ननाममुदितः कृष्णं स्वबुद्धिप्रदम् तं वार्णिसममानयत् स भगवान् स्वाभाविकप्रश्रयः पुत्रावन्तिक आजुहाव च वृषस् तस्याग्रपश्चाद्भवौ
यास्यन्दीर्घपथं प्रदातु ममलं तज्ज्ञानचिन्तामणिं स्वामिनारायणाय स्वाहा इति श्री सत्संगी जीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे धर्मवरप्रदान नाम 38 स्वामिनारायणाय स्वाहा। 39 सुव्रत उवाच स्वामिनारायणाय स्वाहा। तावुपेत्याशुतं नत्वा भ्रातरो बुद्धिमत्तरो निषिदस्तुस्तं निकषा धर्मः प्रोवाच तौ ततः स्वामिनारायणाय स्वाहा। शृणुतं मद्वचः पुत्रो रहस्यं वच्मि वांहितं तच्चावधार्यं हृदये प्रतीतिर्यदि वाचि मे स्वामिनारायणाय स्वाहा। उपासनां यस्य कुर्मो वयं श्रीराधिकापतेः स एव हरिनामायं वर्तते सोदरो हि वां स्वामिनारायणाय स्वाहा। अतोऽद्यदिनतो भक्तिः स्वधर्मेण यमैः सह निश्छद्मास्यैव कर्तव्या स्थेयं वाचि सदास्य च स्वामिनारायणाय स्वाहा। कृष्णाचार्या हि प्रतिदिनं यस्याः कुर्मश्च पूजनं साप्यस्येवेति हि ज्ञात्वा पूजनीया यथा विधि स्वामिनारायणाय स्वाहा। युवाभ्यामुपदिष्टौ प्राङ्मन्त्रौ कृष्णस्य यौ मया तावस्यैवेति विज्ञाय जपनीयावभीष्टदौ स्वामिनारायणाय स्वाहा। भजतो राधरादेनं मदाज्ञावर्तमानयोः भविष्यन्ति हि वा श्रेय इहामुत्र च निश्चितं स्वामिनारायणाय स्वाहा। उन्मूलयिष्यति ह्येष कल्यधर्मेधितान् भुवि असुरान् मनुषाकारान् अशस्त्रोऽपि मनीषया स्वामिनारायणाय स्वाहा। पोषयिष्यति सद्धर्मं ग्लपितं भुवि दुर्जनैः प्रवर्तयिष्यति कृष्ण भक्तिं चैष विशेषतः स्वामिनारायणाय स्वाहा। आचार्यत्वं च युवयोः स्थापयित्वा कुले निजं स्वकीयं धाम परमं प्रयास्यति महायशाः स्वामिनारायणाय स्वाहा। अस्याश्रितास्ततः सर्वे कृष्णस्यास्यैव नित्यदा प्रतिमां पूजयिष्यन्ति यास्यन्ते वात्मवाञ्छितं स्वामिनारायणाय स्वाहा। एतन्निबद्धमर्यादा स्थिताश्चास्य समर्चकाः भक्ताश्चतुर्वर्गसिद्धिं यास्यन्त्येव निजेप्सितां स्वामिनारायणाय स्वाहा। इत्युक्तवती धर्मे तौ प्रहष्टौ तत्क्षणे हरिं प्रणम्यं प्रोचतुः कृष्ण तव स्वः पाहि नौ सदा स्वामिनारायणाय स्वाहा। तावुवाच हरिः प्रीतः कृष्णमेवादराद्युवां भजतं तेन तोक्ष्यामि तिष्ठन्तौ पितृशासने स्वामिनारायणाय स्वाहा। ततस्तौ तु तमेव श्रीकृष्णं भेजतुराद्रितौ तज्ज्ञानं त्विच्छया तस्य क्वचित् भवत्तयोः स्वामिनारायणाय स्वाहा। हर्युपास्त्युपदेशोऽयम् एकादश्या निशोऽन्तिमे या मे सुताभ्यां धर्मेण कृतोऽथार्कोदयो भवत् स्वामिनारायणाय स्वाहा। हरिः प्रपच्छ पितरं भ्रात्रादीनां च शृण्वतां यत्तेभीष्टं हृदि स्यात् ब्रूहि कर्तास्म्यरं पितः स्वामिनारायणाय स्वाहा। तमुवाच तदा धर्मः पूर्णकामोऽस्म्यहं हरे नास्ति भक्तौ तु ते तृप्तिः कृष्ण क्वचन मे हृदि स्वामिनारायणाय स्वाहा। देहपातावधि ततः कर्तुमिच्छामि तामहं किन्त्वशक्तेन पूजादि कर्तुं शक्यं मया न वे स्वामिनारायणाय स्वाहा। अतोऽहं श्रोतुमिच्छामि श्रीमद्भागवतं हरे सार्थं सप्ताहविधिना तत्सम्पादय मे द्रुतं स्वामिनारायणाय स्वाहा। इत्यभीष्टुं पितुः श्रुत्वा हरिर्दृष्टः प्रयश्चतं तदेव कारयामास मण्डपादि यथाविधि स्वामिनारायणाय स्वाहा। रामप्रतापेन तत आनयामास वैष्णवं यथोक्तलक्षणं विप्रं पौराणिकमुरुश्रुतं स्वामिनारायणाय स्वाहा। आपद्धर्मानुसारेण धर्मः कृत्वाथ नेत्यकं विधिं विधिज्ञो विदधे पुराणश्रवणस्य च स्वामिनारायणाय स्वाहा। प्रत्यक्षकृष्णेऽपि सति मर्यादास्थापनाय सः
प्रातिष्ठिपत्कृष्णमूर्तिं सप्ताहावधि पौरटीं स्वामिनारायणाय स्वाहा आदौ निर्विघ्नता सिद्धे समभ्यर्च गणाधिपम् कुलदेवं मारुतिं च ततः कृष्णमपूजत् स्वामिनारायणाय स्वाहा गायत्री कृष्णमन्त्राणां जपार्थं ब्राह्मणान् विदः वव्रे पञ्चैव तेभ्यो दाद्वासो भूषासनादि च स्वामिनारायणाय स्वाहा वृतास्ते तज्जपं चक्रु सप्ताहानि यथाविधि धर्म उच्चासने विप्रं तुमापाविविशत् ततः स्वामिनारायणाय स्वाहा आदौ श्रीमद्भागवतं सम्पूज्य ब्राह्मणं ततः पुपूज व्यासनाम्नैव श्रोतृविप्रांस्ततश्च सः स्वामिनारायणाय स्वाहा ज्वरार्तिरपि मन्दासीत् तस्य धर्मदृढस्थिते दिवा पुराणं शुश्राव समाधिं निशिचापसः स्वामिनारायणाय स्वाहा यथाविधि कथां नित्यं शृण्वतोऽस्य दिनानि षट् ययुश्चतुर्थ्यां भुरुगुजे प्रातस्तामसमापयत् स्वामिनारायणाय स्वाहा सम्पूज्य वाचकं तस्मै स्वर्णमुद्रा सहस्रकं ददो भूषांश्च वासांसि हेमं सिंहं च गां शुभां स्वामिनारायणाय स्वाहा रामप्रतापमुख्यैस्तं गीतवादित्रनिः स्वनैः सहैव प्रापयामास हयारूढं स्वकेतनं स्वामिनारायणाय स्वाहा वृतेभ्यो ब्राह्मणेभ्योऽथ ददावुत्तमदक्षिणां होमं तु देशकालाज्ञो जपात्मकमकारयत् स्वामिनारायणाय स्वाहा पूर्वाह्न एव मिष्टान्नैस्तर्पयामास वाडवान् विसर्जयामास च तान् दत्त्वा भोजनदक्षिणां स्वामिनारायणाय स्वाहा ज्वरार्तिरासीदधिकाथ तस्य रामप्रतापादिषु भक्तवत्सु शीघ्रं ततस्ते स्वजनाश्च सर्वे निषेधुरेत्यान्तिक एव तस्य स्वामिनारायणाय स्वाहा इति श्री सत्संगी जीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे धर्मकृतपुत्रोपदेश श्रीमद्भागवत सप्ताह श्रवण कथन नामेकोनचत्वारिंशोऽध्यायः स्वामिनारायणाय स्वाहा अथ चत्वारिंशोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा पितुः शरीरशैथिल्यं दृष्ट्वा पुत्रा विचक्षणाः आसन् मृत्युतां तस्य निश्चित्युर्हृदि भूपते स्वामिनारायणाय स्वाहा विधिज्ञान् वैदिकान् विप्रान् समाहूय हरिर्द्रुतम् अन्तकर्म विधिं सर्वं पितरं तैरकारयत् स्वामिनारायणाय स्वाहा प्रायश्चितं षडब्दं ते देहशुद्ध्यर्थमादितः प्रत्याम्नायेन हेमांशु विधिनातमकारयन् स्वामिनारायणाय स्वाहा पर्षदोऽनुमते तत्र वपनं प्रागकारयन् शिखाकक्षोपस्थवर्जं स्नानं दशविधं ततः स्वामिनारायणाय स्वाहा पटङ्गानाभिः सहितं रुक्मण्यादिभिष्टरभिः कृष्णमष्टदले विप्रा वेदमन्त्रेस्तमार्चयन् स्वामिनारायणाय स्वाहा प्रायश्चित्ताङ्गगोदानं दानानि च ततो दश गोभूमितिलमुख्यानि विप्रेभ्यस्तमदापयन् स्वामिनारायणाय स्वाहा आमन्नानां तथा प्रस्थान् सहस्रं स्याज्य दक्षिणान् अदापयस्तथोत्क्रान्ति धेनुं वेतरणीं ततः स्वामिनारायणाय स्वाहा ऋणधेनुं पापधेनुं मोक्षधेनुं च तेन ते अदापयन् मुख्यकल्पम् आश्रित्यैव नराधिप स्वामिनारायणाय स्वाहा एकदण्डाकृतिश्वासं त्रं दृष्ट्वाथ सुतादृतं तीर्थोदकेन स्नपयान् चक्रुसाश्रुविलोचनः स्वामिनारायणाय स्वाहा गोमयेनोपलिप्तायां भुव्यास्तीर्यकुशां स्थिलान् विकीर्य बहुलांस्तत्रो दक्षिरस्कमसुषुपन् स्वामिनारायणाय स्वाहा ततः संकीर्तनं ह्येव नाम्नां कृष्णस्य ते किलः चक्रुरुचेर्बन्धुजनाः सर्वदुःखापहारिणां स्वामिनारायणाय स्वाहा पुरः स्थिते भगवति स्थिरीकृतविलोचनः धर्मोऽप्यनन्यभावोऽथ जहौ सद्यः कलेवरं स्वामिनारायणाय स्वाहा हरेः प्रासाद् निर्मुक्तो दुर्वासः शापबन्धनात्
सद्य एवं तनुं दिव्यां प्रपेदे च सुखेन सह स्वामिनारायणाय स्वाहा ततो भक्त्यादिभिः साकं कृष्णं तं पुत्ररूपिणं सेवमानः सदा तस्य पार्श्व एवावसत्स वै स्वामिनारायणाय स्वाहा परासुं तं विलोक्याथ सूतास्त्रत्रोचितं व्यदुः रोदनस्य निषिद्धत्वा तद्दानीं धैर्यमास्थितः स्वामिनारायणाय स्वाहा वपनं कारयित्वा ते सस्नुः शीतोदकेन च पितृमेधविधानेन तत्कर्माचरदग्रजः स्वामिनारायणाय स्वाहा ऊर्ध्वोच्छिष्टादिदोषाणां सर्वथैव व्यसम्भवात् प्रायश्चितं तन्मित्तं नाचाचारः स वै पितुः स्वामिनारायणाय स्वाहा अधिकारस्य सिद्ध्यर्थं पितुरुत्तरकर्मणि स्वयं तु कृच्छ्रप्रतिमा स्वर्णसङ्कल्पमाचरत् स्वामिनारायणाय स्वाहा धृतिनाभ्यश्च संस्राप्य प्रेतं वसनमेककं परिधाप्यसितं नूत्नं प्रागवत् स्वापयच्च सः स्वामिनारायणाय स्वाहा अन्यच्च तादृशं वासस्तमाच्छादयदुत्तमं ततश्चन्दनपुष्पस्रगुलालादिभिरार्चिचत् स्वामिनारायणाय स्वाहा छिद्रेषु सप्तसु स्वर्णखण्डकान् समुखादिषु प्रक्षिप्योत्क्रमणश्राद्धं मृतस्थाने चकार च स्वामिनारायणाय स्वाहा शवनाम्ना तत्र पिण्डम् अपसव्येन सत्वदात् द्वारदेशे पान्थनाम्ना चैकोद्दिष्टविधानतः स्वामिनारायणाय स्वाहा प्रेतं वंशकटे बद्ध्वा वाससाच्छादितं ततः पुत्राः सपिण्डाः स्वजनाः प्राचीं नीरहरन् दिशं स्वामिनारायणाय स्वाहा ज्येष्ठो रामप्रतापस्य नन्दरामाभितः सुतः मृत्स्थाल्यां लौकिकं वह्निं गृहीत्वा चरदग्रतः स्वामिनारायणाय स्वाहा दद्दौ पिण्डं तृतीयं च चत्वरेखे च राख्यया रामप्रतापः प्रेताय विश्रामे भूतसंज्ञया स्वामिनारायणाय स्वाहा चलन्ति स्माग्रतो वृद्धाः कनिष्ठाः पथिता ननु स्त्रियस्तु चत्वरान्तं तमनुव्रज्य ययुर्नदीं स्वामिनारायणाय स्वाहा श्मशाने शवमास्थाप्य चितास्थाने ग्रजः सुतः सप्रेताय ददौ पिण्डं विधिवत् साधक्याख्ययः स्वामिनारायणाय स्वाहा कृतायां संस्कृतं भुवि तुलस्यश्वत्थचन्दनैः चितायां स्थापिते वह्नौ क्रव्यादेथ जुहावतं स्वामिनारायणाय स्वाहा स्नपितं धृतलिप्तं तमेकवस्त्रमवाङ्मुखं हुत्वा ददग्धे तस्मिंश्च सतिलार्जाहुतिर्ददौ स्वामिनारायणाय स्वाहा पुत्रादयस्ततो गाढं रुरुदुस्तत्र बन्धवः दग्धप्रायेथ तस्मिंस्ते ह्युत्तस्थुः सशुचो नृप स्वामिनारायणाय स्वाहा अपश्यन्तश्चिता भूमिं परस्कृत्य कनीयसः सरयुयुं ते ययुः सर्वे स्मरन्तस्तं महानदीं स्वामिनारायणाय स्वाहा तत्र प्रक्षाल्य वासांसि तान्येव परिधाय च शिखामुन्मुच्य सस्नुस्ते वृद्धपूर्वं प्रविश्यतां स्वामिनारायणाय स्वाहा सकृन्निमज्जेत्य तटं प्राचीनाविति नश्चते तत्राचम्यं शिखा बन्ध्वा दक्षाग्राना ददुः कृशान् स्वामिनारायणाय स्वाहा ददुर्जलाञ्जलीन् स्त्रीन् प्रेतायापाङ्मुखाश्च ते पितृतीर्थेन सतिलान् वदन्तो गोत्रनामनि स्वामिनारायणाय स्वाहा पुत्राः सपिण्डाश्च तथा सोदका इतरेऽपि च दुदुर्दाधाञ्जलिं नित्थं तस्मै सबन्धिनो नरः स्वामिनारायणाय स्वाहा पुनः स्नात्वाथ वासांसि परिधायेतराणि ते उपाविशन्नदीतीरे शोकव्याकुलितान्तराः स्वामिनारायणाय स्वाहा शोकापनोदं बहुधा चक्रुस्तेषां पुरोकसः वृद्धाधिराः पुराणज्ञा नृपते प्राङ्निदर्शनैः स्वामिनारायणाय स्वाहा कनीयसः पुरस्कृत्य तत ईयुर्गृहाञ्छनैः अपश्यन्तः पराक् सर्वे पङ्क्तिभूता अधोमुखाः स्वामिनारायणाय स्वाहा स्नात्वा त्रियस्तु शोकार्तास् तेषामग्रतः आलयम् आययुर्मिलितः सर्वा रुदन्त्यस्ते च ता अनु स्वामिनारायणाय स्वाहा
विदश्य निम्बपत्राणि द्वारि स्थित्वा ततो नलं वृषभादींश्च संस्पृश्य विविशुस्ते निकेतनं स्वामिनारायणाय स्वाहा आश्वाश्च रुदतः पुत्रान् सपिण्डाद्यास्ततो नरः स्वस्वं गृहं ययुः सर्वा तास्त्रियाश्चाश्च तत्स्त्रियः स्वामिनारायणाय स्वाहा शोधयित्वा गृहं पुत्रा ब्रह्मचर्यपरायणाः दशाहमासताक्षारलवणाशाश्च भूषयाः स्वामिनारायणाय स्वाहा सन्त्यक्त सर्वभोगाश्च हास्यहर्षादिवर्जिताः प्रत्ययं भगवद्गीतां शुश्रूवृश्च दिनात्यये स्वामिनारायणाय स्वाहा दशाहानैसपिण्डाश्च सोदकास्तु दिनत्रयं पालयामासुराशौचम् अस्पृशन्तोऽन्यमानवान् स्वामिनारायणाय स्वाहा गोत्रसबन्धरहिता अपि शिष्याश्च तस्य ये अशोचं पालयामासुः पक्षिणीं सर्व एव ते स्वामिनारायणाय स्वाहा अर्घ्यान्तां मानसीं सन्ध्यां कुशवारि विवर्जितां चक्रुस्तेऽर्घ्यं तु प्रत्यक्षं ददुः सूर्याय सूतके स्वामिनारायणाय स्वाहा कृष्णपूजां हृदां चक्रुदृशा तत्प्रतिमेक्षणं विदधुस्तुते नित्यं वैश्वदेवं तु नाचरन् स्वामिनारायणाय स्वाहा वर्णीव्रतस्थो निजनित्यकर्म हरिस्तु सर्वं विधिवच्चकार पाकं स्वहस्तेन पृथग् विधाय स्वानस्पृशन् वै बुभुजेऽनुघस्रं स्वामिनारायणाय स्वाहा इति श्री सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे प्रथमप्रकरणे धर्मदेहोत्सर्गे तद्दाहविधिनाम 40 स्वामिनारायणाय स्वाहा वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये। ओम श्री स्वामिनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री स्वामिनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री स्वामिनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री वासुदेवाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री नरनारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री प्रभवे नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री भक्ति धर्मात्मजाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री अजन्मने नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री नारायणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री हरये नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री हरि कृष्णाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री घनश्यामाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री धार्मिकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री भक्तिनंदनाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री बृहद्वतधराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री शुद्धाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री राधा कृष्ण इष्ट देवताय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री मरुत्सुत प्रियाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री काल भैरवाद्यति भीषणाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री जितेन्द्रियाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री जीताहाराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तीव्र वैराग्याय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री आस्तिकाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री योगेश्वराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री योग कला प्रवृते नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री अतिधैर्यवते नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री ज्ञानिने नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री परमहंसाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तीर्थकृते नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तीर्थिकार्चिताय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री क्षमानिधे नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री सदोनिद्राय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री ध्याननिष्ठाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री तपः प्रियाय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम श्री सिद्धेश्वराय नमः। ओम श्री स्वामिनारायणाय स्वाहा। ओम स्वतंत्राय नमः।
ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्म विद्या प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पाषंडोच्छेदन पटवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम स्वस्वरूपाचल स्थिते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रशांत मूर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निर्दोषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री असुरगुरुवादि मोहनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री तिकारुण्य नयनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ऊर्ध्वार्ध प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री महाव्रताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साधुशीलाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साधु विप्र प्रपूजकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साकार ब्रह्मवर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कालदोष निवारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सत्शास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सद्य समाधि स्थितिकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कौलद्वीषे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कलितारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निर्दम्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वाग्मिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम चतुर्वगफलप्रदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निर्मत्सराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अतिपावनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धर्ते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अपराजिताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री आसमुद्रांत सत्कीर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री उदाराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सहजानंदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री साध्विधोन प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कंदर पदर पदलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वैष्णवक्रतुकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पंचायतन सनमानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रगल्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम निस्पृहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अरोषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री षडूर्मि विजय क्षमाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निरहंकृतये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अद्रोहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ऋजवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नियामकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री उपशमस्थितये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री विनेवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री गुरुवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अजातवैरिणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निर्लोभाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री महापुरुषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री आत्मदाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अखंडितार्ष मर्यादाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री यमदूत विमोचकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पूर्णकामाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सत्यवादिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री गुणग्राहिणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री गतस्मयाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सदाचार प्रियतराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता
જય સ્વામિનારાયણ ભગવાનની જય. શ્રી હરિકૃષ્ણ મહારાજની જય. શ્રી રાધારમણ દેવની જય. શ્રી લક્ષ્મીનારાયણ દેવની જય. શ્રી નરનારાયણ દેવની જય. શ્રી ગોપીનાથજી મહારાજની જય. શ્રી મદન મોહનજી મહારાજની જય. શ્રી કાષ્ટભંજન દેવની જય. જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુ નામી પ્રભુ જય સદગુરુ સ્વામી ચરણ સરોજ તમારા બંધુ કર જોડી પ્રભુ બંધુ કર જોડી ચરણે શીશ ધરાતી ચરણે શીશ ધરાતી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વામી નારાયણ નર ભ્રાતા ત્રીજ કુળ તનુ ધારી પ્રભુ દ્વિજ કુળ તનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતા અવિનાશી પ્રભુ કરતા અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણાનિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સીધી પ્રભુ જય સદગુરુ સ્વામી જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુ નામી પ્રભુ જય સદગુરુ સ્વામી બોલો સ્વામિનારાયણ ભગવાનની જય. अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए. सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए.